सर्वेभ्यः नमो नमः। सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे अलङ्कारलक्षणो नाम षोडशोऽध्यायं शृणुमः। विभूषणं चाक्षरसंहतिश्च शोभाभिमानौ गुणकीर्तनं च प्रोत्साहनोदाहरणे निरुक्तं गुणानुवादोऽतिशयः स हेतुः सारूप्यमिथ्याध्यवसायसिद्धिः पदोच्चयाक्रन्दमनोरथाश्च आख्यानयाज्ञाप्रतिषेधपृच्छात् दृष्टान्तनिर्भासनसंशयाश्च आशीः प्रयोक्तिः कपटः क्षमा च प्राप्तिश्च पश्चात्तपनं तथैव अर्थानुवृत्तिर्ह्युपपत्तियुक्ति कार्यानुनीति परिदेवनं च षट्त्रिंशदेतानि तु लक्षणानि प्रोक्तानि वै भूषणसंहितानि काव्येषु भावार्थगतानि तज्ञैः सम्यक् प्रयोज्यानि यथारसं तु अलङ्कारिर्गुणैश्चैव बहुभित्यदलङ्कृतं भूषणैरिव विन्यस्तैस्तद्भूषणमिति स्मृतं यत्राल्पैरक्षरैश्लिष्टैर्विचित्रार्थोपवर्णनं तदप्यक्षरसङ्घातं विद्यालक्षणसंज्ञितं सिद्धैरर्थैः समं कृत्वा ह्यसिद्धोऽर्थः प्रसाद्यते यत्र श्लष्णा विचित्रार्था सा शोभेत्यभिसंज्ञिता धार्यमाणस्तु बहुभिर्वचनैः कार्ययुक्तिभिः न यः पर्यवतिष्ठेत सोऽभिमानस्तु संज्ञितः कीर्त्यमानैर्गुणैर्यत्र विविधार्थसमुद्भवैः दोषान् परिकथ्यन्ते तज्ज्ञेयं गुणकीर्तनम् उत्साहजननैः स्पष्टैरर्थैरौपम्यसंज्ञकैः प्रसिद्धैरुपगूढं च ज्ञेयं प्रोत्साहनं बुधैः यत्रैकस्यापि शब्दस्य दर्शनात् सुबहून्यपि यान्ति सिद्धिमनुक्तानि तदुदाहरणं स्मृतं निरुक्तं द्विविधं प्रोक्तं तथ्यं चातथ्यमेव च सिद्धिपूर्वं भवेत् तथ्यम् अतथ्यं चाप्रसाधितं गुणानुवादो हितानाम् उत्तमैरुपमाकृतः उत्तमार्थाद्विशिष्टो यः स चाप्यतिशयः स्मृतः बहूनां भाषमाणानाम् अनेकार्थविनिर्णयात् सिद्धौ समानवचनं हेतुरित्यभिसंज्ञितः अपदेशस्तु परोक्षो यस्मादुत्पद्यतेऽनुकरणेन लक्षणसमानकरणात् सारूप्यं तत्तु विज्ञेयम् अभूतपूर्वैर्यत्रार्थैस्तत्तुल्यार्थस्य निर्णयः समिथ्याध्यवसायस्तु प्रोच्यते काव्यलक्षणम् बहूनां च प्रधानानां मध्ये यन्नाम कीर्त्यते एकार्थसाधनकृतं सा सिद्धिरिति कीर्तिता गुणैर्बहुभिरेकार्थैः पदैर्यः सम्प्रशस्यते पदोच्चयं तु तं विद्यान् नानार्थकथनात्मकम् आत्मभावमुपन्यस्य परसादृश्ययुक्तिभिः
तीव्रार्थभाषणं यत् स्यात् आक्रन्दः स तु कीर्तितः हृदयस्थस्य भावस्य सुश्लिष्टार्थप्रदर्शकम् अन्यापदेशकथनं मनोरथ इति स्मृतः पृष्ठेरपृष्ठेरथवा निर्णयः क्रियते तु यः आख्यानमिति तज्ज्ञेयं लक्षणं नाटकाश्रयम् आदौ यत्क्रोधजननमन्ते हर्षप्रवर्धनं यत्तु प्रियं पुनर्वाक्यं सा याज्ञा परिकीर्तिता कार्येषु विपरीतेषु यदि कश्चित् प्रवर्तते निवार्यते च कार्यज्ञैः प्रतिषेधः प्रकीर्तितः यत्राकार्योद्भवेर्वाक्यैरात्मानम् अथवा परं पृच्छन्निवाभिधत्तेऽर्थं सा पृच्छेत्यभिसक्निता विद्वान् पूर्वोपलब्धौ यत् समत्वमुपपादयेत् निदर्शनकृतस्तज्ञैः सदृष्टान्त इति स्मृतः अनेकयुक्ति यद्वाक्यम् अनेकार्थप्रसाधकम् अनेकवचनैर्युक्तं तन्निर्भासनमुच्यते अपरिज्ञाततत्त्वार्थं यत्र वाक्यं समाप्यते सोऽनेकत्वाद्विचाराणां संशयः परिकीर्तितः यथा शास्त्रार्थसम्पन्नां मनोरथसमुद्भवाम् अप्रार्थनीयामन्यां वा विदुस्तामाशिषं बुधः आदौ यत्क्रोधजननम् अन्ते हर्षप्रवर्धनं तत्प्रियं वचनं ज्ञेयम् आशीर्वादसमन्वितं चलयुक्त्या त्वन्येषाम् अभिसन्धानाभिभावकं कपटं द्वितिप्रयोगयुक्तौ विज्ञेयः कपटसङ्घातः दुर्जनोदाहृतैरूक्षैः सभामध्येऽभिताडितः अक्रोधः क्रोधजननैर्वाक्यैर्यः साक्षमा भवेत् दृष्ट्वैवावयवं कञ्चित् भावो यत्रानुमीयते प्राप्तिं तामभिजानीयात् लक्षणं नाटकाश्रयम् अकार्यं सहसा कृत्वा अकृत्वा कार्यमथापि वा सन्तापो मनसो यस्तु पश्चात्तापः स कीर्तितः प्रश्रयेणार्थसंयुक्तं यत्परस्यानुवर्तनं स्नेहाद्दाक्षिण्ययोगाद्वा सानुवृत्तिस्तु सक्निता प्राप्तानां यत्र दोषाणां क्रियते शमनं पुनः साज्ञेयाह्युपपत्तिस्तु लक्षणं नाटकाश्रयम् साध्यते योऽर्थसम्बन्धो महद्भिः समवायत परस्परानुकूल्येन सा युक्तिः परिकीर्तिता यत्रापसारयन् दोषं गुणमर्थेन योजयेत् गुणाभिवादं दोषान् वा कार्यं तल्लक्षणं विदुः अपूर्वक्रोधजनितम् अपराधं प्रमृज्य यत् सेवार्थं मधुरं वाक्यं सानुनीतिः प्रकीर्तिता दोषैर्यतन्यनामोक्तैः प्रसिद्धार्थैः प्रयोजितम् अन्यत्रार्थेन सम्बद्धं ज्ञेयं तत्परिदेवनम् उपमादीपकं चैव रूपकं यमकं तथा
काव्यस्येते ह्यलङ्काराश्चत्वारः परिकीर्तिताः यत्किञ्चित् काव्यबन्धेषु सादृश्येनोपमीयते उपमा नाम सा ज्ञेया गुणाकृतिसमाश्रया एकस्यैकेन साकार्या ह्यनेकेनाथवा पुनः अनेकस्य तथैकेन बहूनां बहुभिस्तथा तुल्यं ते शशिना वक्त्रम् इत्येकैनेकसंश्रया शशाङ्कवत् प्रकाशन्ते ज्योतिंषीति भवेत्तु या एकेनानेकविषया सोपमा परिकीर्तिता श्येन बर्हिण गृध्राणां तुल्याक्ष इति या भवेत् एकस्य बहुभिः सा स्यात् उपमा नाडकाश्रया बहूनां बहुभिर्ज्ञेया घना इव गजा इति प्रशंसा चैव निन्दा च कल्पिता सदृशी तथा किञ्चिच्च सदृशी ज्ञेया ह्युपमा पञ्चधा बुधैः दृष्ट्वा तां तु विशालाक्षीं तुतोषमनुजाधिपः मुनुभिः साधितां कृच्छ्रात् सिद्धिं मूर्तिमतीमिव सा तं सर्वगुणैर्हीनं सस्वजे कर्कशच्छविं वने कण्डकिनं वल्ली दावदत्थमिव द्रुमम् क्षरन्तो दानसलिलं लीलामन्धरगामिनः मतङ्गजा विराजन्ते जङ्गमा इव पर्वताः यत्त्वयाद्य कृतं कर्म परिचित्तानुरोधिना सदृशं तत्तवैव स्यात् अतिमानुषकर्मणः सम्पूर्णचन्द्रवदना नीलोत्पलदलेक्षणा मत्तमातङ्गगमना सम्प्राप्तेयं प्रिया मम उपमाया बुधैरेते ज्ञेया भेदा समासतः शेषाये लक्षणैर्नोक्ता संसाध्यास्तेऽपि लोकतः नानाधिकरणस्थानां शब्दानां सम्प्रदीपनः एकवाक्येन संयोगो यस्तद्दीपकमुच्यते सरांसि हंसैः कुसुमैश्च वृक्षा मत्तैर्द्विरेफैश्च सरोरुहाणि गोष्ठीभिरुद्यानवनानि चैव तस्मिन्न शून्यानि सदा क्रियन्ते स्वविकल्पेन रचितं तुल्यावयवलक्षणं किञ्चित् सादृश्यसम्पन्नं यद्रूपकं रूपकं तु तत् पद्माननास्ताः कुमुदप्रहासा विकासिनीलोत्पलचारुनेत्राः वापी स्त्रियो हंसकुलेर्न तद्भिरेजुरन्योन्यमिवालपन्त्यः शब्दाभ्यासस्तु यमकं पादादिषु विकल्पितं विशेषदर्शनं चास्य गततो मे निबोधत पादान्तयमकं चैव काञ्चीयमकमेव च समुद्गयमकं चैव विक्रान्तयमकं तथा यमकं चक्रवालं च
सन्दष्टयमकं तथा पादादियमकं चैव तथा म्रीडितमेव च चतुर्व्यवसितं चैव मालायमकमेव च एतद्दशविधं ज्ञेयं यमकं नाडकाश्रयम् चतुर्णां यत्र पादानाम् अन्ते स्यात् सममक्षरं तद्वै पादान्तयमकं विज्ञेयं नामतो यथा दिनक्षयात् सम्भृतरश्मिमण्डलं दिवीव लग्नं तपनीयमण्डलं विभाति ताम्रं दिवि सूर्यमण्डलं यथा तरुण्यास्तनभारमण्डलम् पादस्यादौ तथान्ते च यत्र स्यादां पदे समे तत्काञ्जीयमकं नाम विज्ञेयं सुरिभिरथ्याः यामं चन्द्रवतीनां द्रवतीनां व्यक्ताव्यक्तासारजनीनां रजनीनां फुल्ले सभुमरे वाभ्ररे वा रामा विस्मयते च स्मयते च अर्थेनैकेन यद्वृत्तं सर्वमेव समाप्यते समुद्गयमकं तत्तु विज्ञेयं नामतो यथा केतकी मुकुलपाण्डुरदन्त शोभते प्रवरकाननहस्ति केतकी मुकुलपाण्डुरदन्त शोभते प्रवरकाननहस्ति एकैकं पादमुत्क्रम्य द्वौ पादौ सदृशौ यदि विक्रान्तयमकं नाम विज्ञेयं नामतो यथा स पूर्वं वारणो भूत्वा द्विशृङ्ग इव पर्वतः अभवद्दन्तवैकल्यात् विशृङ्ग इव पर्वतः पूर्वस्यान्तेन पादस्य परस्यादित्यदासमः चक्रवच्चक्रवालं तत् विज्ञेयं नामतो यथा तलैस्तथा शत्रुभिराहता हताश्च खगैश्च सर्वैर्युधि सञ्चिताश्चिताश्चिताधिरूढा निहतास्तलैः आदौ द्वे यत्र पादे तु भवेतामक्षरे समे सन्दष्टयमकं नाम विज्ञेयं तद्बुधैर्यथा पश्य रमणस्य मे गुणान् येन वशगां करोति मां येन हि ममैति दर्शनं तेन वशगां करोति माम् आदौ पादस्य यत्र स्यात् समावेशः समाक्षरः पादादियमकं नाम विज्ञेयं नामतो यथा विष्णुः सृजति भूतानि विष्णुः संहरते प्रजाः विष्णुः प्रसूते त्रैलोक्यं विष्णुर्लोकाधिदैवतम् पादस्यान्त्यं पदं यत्र द्विर्द्विरेकमिहोच्यते ज्ञेयमाम्रेडितं नाम यमकं तत्तु सूरिभिः विजृम्भितं विश्वहितं मुहुर्मुहुः कथं विधेयस्मरणं पदे पदे
यथा च ते ध्यानमिदं पुनः पुनर्ध्रुवं गता ते रजनी विना विना। सर्वे पादा समायत्र भवन्ति नियताक्षराः चतुर्व्यवसितं नाम तद्विज्ञेयं बुधैर्यथा। सवारणानामयमेव कालः सवारणानामयमेव कालः सवारणानामयमेव कालः सवारणानामयमेव कालः। नानारूपैश्वरैर्युक्तं यत्रैकं व्यञ्जनं भवेत् तन्मालाया यमकं नाम विज्ञेयं काव्यकोविदैः। लली बली हली माली शूली खेली सली जली खलो बलो चलो लाक्षो मुसली त्वाभिरक्षतु। असौ हि रामादिति विग्रह प्रिया रह प्रगत्भारमणं रहो गतं रतेन रात्रौ रमयेत् परेण वा न चेदुदेश्यत्यरुणः पुरोरिपुः। स पुष्कराक्षः क्षतजोक्षिताक्षः क्षरत्क्षतेभ्यः क्षतजं दुरीक्षं क्षतेर्गवाक्षैरिव संवृताङ्गः साक्षात् सहस्राक्ष इवावभाति। एभिरर्थक्रियायुक्तैः काव्यं कुर्यात्तु लक्षणैः अधः परं प्रवक्ष्यामि काव्यदोषान् गुणांस्तथा। इति भारतीये नाट्यशास्त्रे अलङ्कारलक्षणो नाम षोडशाध्यायस्य प्रथमभागः समाप्तः। धन्यवादः।